हरि ओं श्री सुब्रह्मण्यकरावलं भाष्टकम् हे पाद श्रीपार्वतीशमुखपङ्गज वल्ली श्रीशादिदेवगणपूजिवपादपद्मा मम देहि करावलम्बम् देवादिदेवसुधदेवगणाधिनाथ देवेन्द्र देवर्षिनारदमुनीन्द्रसुगीतकीर्ते देवर्षि नारद वल्लीशनाथ मम देहि करावलम्बम्

श्रीकुण्डलीशद्र्यदतुण्ढशिखीन्द्रवाह वल्लीशनाथमम देहि करावलम्बम् देवादिदेवरथमण्डलमध्यमेत्या देवेन्द्रपीठनगरं दृढचापहस्ता शूरं निहत्य वल्ली मम देहि करावलम्बम् हीरादिरत्नवरयुक्तकिरीडहार केयूरकुण्ठलसत्कवजाभिराम हे वीरतारकजयामरवृन्दवन्द्य वल्ली शनाथमम देहि करावलम्बम् पञ्जाक्षरादिमनुमन्त्रितङ्गतोयै पञ्जामृतै प्रमुदितेन्द्रमुखैर्मुनीन्द्रै पट्टाभिषिक्तमवक्तनयासनाथा वल्लीशनाथमम देहि कराबलम्बम् श्रीकार्तिकेयकरुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुष्टचित्तं सिक्त्वा तु मामवकलानिधिकोडिकान्द वल्लीशनाथ मम देहि करावलम्बम् वल्लिशनाद मम देहि करावलम्बं मम देहि करावलम्बम्